प्रभातं नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च सुधर्मां श्रोतुं साम्प्रतं सुधर्मा श्रूयन्ताम्। भारत केन्यायोः बान्धव्ये वृद्धिः। नवदेहली। भारतस्य प्रधानमन्त्री श्री नरेन्द्र मोदी केन्या देशस्य राष्ट्रपतिना विलियम समोई रूटो वर्येण सह वार्तालापम् अकरोत्। क्रीडा सूचना प्रौद्योगिकी शिक्षा एताभिः सह विभिन्न क्षेत्राणां विचार विमर्शनेन भारत केन्या देशयोः मध्ये पंचविचारेषु सन्धानम् अभवत्। प्रधानमंत्री श्री नरेन्द्र मोदी भारतस्य विदेशी नीतौ आफ्रिका देशाय आद्यता दत्ता अस्ति। गते 10 वर्षेषु भारतम् आफ्रिका देशेन सह सहयोगाभिवृद्धये कार्यं कुर्वत् अस्ति इति रूटो वर्यम् उद्दिश्य अकथयत्। श्रोतारः अग्रे सरामः। वायुसैन्य आद्य महिला अग्निवीर दलम बेलगावी सांबा। वायु सांबा एयरमैन प्रशिक्षण केंद्रे एयरमैन प्रशिक्षण केंद्रे प्रशिक्षितानां 53,100 युवतीनां देशस्य आद्यस्य महिला अग्निवीर वायुदलस्य निर्गमन पथ संचालनं सञ्जातम्। अग्निवीर योजनायां 80,220 युवकाः 53,100 युवतयः 22 सप्ताहानां कठिनं प्रशिक्षणं प्राप्य निर्गमन पथ संचालनद्वारा नौकादलं प्राविशत्। एतासु 10 युवतयः बेंगलुरु यलहंका वायुदल केन्द्रे सेवां करिष्यन्ति। एतत् प्रशिक्षणे उत्तमां साधनां कृतवद्भ्यः पारितोषिकानि वितीर्णानि यशस्वीरूपेण प्रशिक्षणं प्राप्य बहिरागतान् पुत्रान् दृष्ट्वा पालकाः समतुष्यन् अग्निवीरैः गौरव वन्दनं स्वीकृतवान्। एयर मार्शल रद्विशः भाषमाणः अग्निवीराः 4 वर्षाणाम् अनन्तरमपि सैन्ये सेवां कर्तुं प्रभवन्ति। 4 वर्षाणां पूर्तौ सेवायाः विस्तरणाय अवकाशः कल्पयिष्यते इति अवदत्। अग्निवीर वायु योजनायां प्रतिवर्षं 47,000 योधानां सैन्ये प्रवेशः कार्यते। तेषु 25% योधाः शाश्वत सेवार्थं 15 वर्षकालं स्वीकरिष्यन्ते। अवशिष्टेभ्यः निवृत्ते अवकाशं प्रकल्प्य प्रत्येकं व्यक्तये रूप्यकं 11 प्रायः 11 लक्षं प्रदास्यन्ते इति असूचयत्। श्रोतारः अग्रे सरामः। भारतीय सैनिकाः पुनरागच्छन्ति मालदीव्स्। भारत सर्वकारः मालदीव्स् देशे स्थितान् 75 योधान् पुनः आनेतुं निर्णयत्। मालदीव्स् देशस्य नूतनः राष्ट्रपतिः मोहम्मद मुइज़्ज़ु वर्यः स्वयं अमुं विषयं प्राकटयत्। परं भारतस्य विदेशीय मन्त्रालयद्वारा कापि मणितिः अस्मिन् विचारे न दत्ता। चीना देशस्य परतया सर्वदा तिष्ठन् राष्ट्रपतेः मोइज़ुः भारत सर्वकारेण सह अस्मिन् विषये चर्चाम् अकरोत्। भारतीय सैनिकानां प्रेषणे अनुमतिः प्राप्ता। एवमेव अभिवृद्धि योजनायाः अंगतया समिति संरचनायाः अपि चिन्तनम् अस्ति इति अकथयत्। 10,200 वत्सरे 13,200 वत्सरे च भारत सर्वकारः 2 लघु युद्ध विमानानि मालदीव्स् देशाय उपायन रूपेण अयच्छत्। 20,200 वत्सरे अपि पुनरेकं युद्ध विमानम् अदात्। परम अस्मिन् विषये मालदीव्स् देशे संसदि कोलाहलः समजति। विपक्षस्य नेता सोनिलः भारतदेशः प्रथमः इति सर्वदा मालदीव्स् देशेन चिन्त्यते इति आरोपम् अकरोत्। किन्तु
भारत देश उपायन रूपेण दत्तैः विमानैः युद्ध संदर्भे अन्वेषणं विषम स्थितौ संलग्न सैनिकानां रक्षणं च कार्यम् इति अवदत्। एवमेव तदर्थं माल्डीव्स् देशस्य विज्ञप्तिं पुरस्कृत्य 75 सैनिकाः अपि प्रेषिताः अवर्तन्त। तदनु विपक्षाः भारतदेशः बहिर्गच्छतु इति अभियानम् आरभन्त। भारतीयसैनिकाः भारतं प्रति निवर्तेरन् इति आसीत् तेषाम् अपेक्षा। अधुना वार्तालापं कृत्वा सैनिकप्रेषणाय निर्णयः स्वयकारी। श्रोतारः अग्रे श्रावः। इंडिया घटबंधने अपस्वरः। नवदेहली राज्यत्रयस्य विधानसभा निर्वाचने कांग्रेस पक्षः तीव्ररीत्या पराजयं प्राप्नोत्। भारतीय जनता पक्षः भूरिमतैः विजयं प्राप्नोत्। भारतीय जनता पक्षं पराजयितुम् एव जाते विपक्षाणां कूटे इंडिया गठबंधने प्रस्तुतम् अपस्वरः श्रूयमाणोऽस्ति। इंडिया कूटस्य प्रमुख सदस्य ममता बनर्जी अयं कांग्रेस पराजयः न तु जनान्। इंडिया कूटस्य सदस्य पक्षैः स्थान वितरण संधानं विना कांग्रेस पराजयत। तेलंगाणे जीतः, अन्यत्र मतानि भारतीय जनता पक्षः स्वीकरोत्। एतत् वास्तवं स्थान वितरणं भवेत् इति सूचितवती। कांग्रेस पक्षः मतविभाजनेन पराजयत इति विधानसभाधिवेशने अकथयत्। श्रोतारः अग्रे सरामः। वायुसैन्यस्य युद्धविमानपतनं भाग्यनगरं हैदराबाद। भारतीय वायुसैन्यस्य प्रशिक्षण युद्धविमानं तेलंगाना प्रान्तस्य मेग्डाल मण्डले सोमवासरे अपतत्। फलितरूपेण द्वौ चालकौ मृतौ। मेडक मण्डलस्य तुप्रान प्रदेशे हैदराबाद वायुसैन्य संस्था संबद्धं पिलाटस पीसी-के विमानं स्थानरीत्या प्लवनम् आरभत। यथारीत्या प्लवनम् आरभत परम् अपतत्। घटनायाः कारणं ज्ञातुम् आन्तरिकविचारणा कार्यते। आन्तरिकविचारणा कार्या इति भारतीयं वायुदलम् आदिशत्। श्रोतारः अग्रे सरामः। अधिकारी उच्चाटितः। नवदेहली तेलंगाना राज्ये मतगणनायाः समये एव नीतिसंहिताम् उल्लङ्घ्य कांग्रेस पक्षस्य नायकम् अवलोक्य पुष्पगुच्छम् अयच्छत् इति धिया राज्यसारक्षक महानिर्देशकः अंजनीकुमारः निर्वाचनायोगेन उच्चाटितः अस्ति। अंजनीकुमारः कांग्रेस पक्षस्य राज्याध्यक्षेण अभ्यर्थिना रेवंत रेड्डी वर्येण सह मतगणनायाः समाप्तो इव अमेलित्। जयं पुरस्कृत्य तस्मै पुष्पगुच्छं दत्त्वा शुभाशयं व्यतरत्। अतः महानिर्देशकस्य कार्यम् इदं नीतिसंहितायाः स्पष्टम् उल्लङ्घनम् अस्ति। यतः नीतिसंहितायाः अवसरे ये केऽपि सर्वकारीय अधिकारिणः राजकीयनायकैः सह न मिलेयुः इति अस्ति नियमः। श्रोतारः अग्रे सरामः। कुन्तक विचारस्य वैशिष्ट्यं कविः प्रपञ्चगतान् विचारान् तत्तत् स्वभावरूपेण यथावत् वर्णयेत् वा स्वप्रतिभया वस्तूनि अविद्यमानान् अपि अतिशयान् आरोप्य वर्णयेत् वा इति विमर्शकाः बहु कालात् विचारयन्ति। पूर्वो मार्गः स्वभावोक्तिः इति, द्वितीयः तु वक्रोक्तिः इति कथ्यते। एतद् द्वयम् एव भरतो नाट्यशास्त्रे लोकधर्मी नाट्यधर्मी इति व्यपदिशति। दण्डी च उवाच भिन्नं द्विधा स्वभावोक्तिः वक्रोक्तिश्च इति वाङ्मयम् इति। कुन्तकः वक्रोक्तिः एव शब्दार्थयोः काव्यत्वापादकं जीवितम् इति आह। स्वभावोक्तेः अलङ्कारत्वम् अपि स न अंगीकरोति। यदा अलंकारकृतां येषां स्वभावोक्तिः अलंकृतिः संधिं कृत्वा यदि पठामश्चेत् अलंकारकृतां येषां स्वभावोक्तिरलंकृतिः अलंकार्यतया तेषां किमन्यदवशिष्यते। स्वभाव व्यतिरेकेण वक्तुमेव न युज्यते वस्तु तद्रहितं यस्मान् निरुक्ताख्यं प्रसज्यते।
शरीरं चेदलङ्कारः किमलङ्कुरुते परम् आत्मैव नात्मनः स्कन्धं क्वचेदप्यधिरोहति भूषणत्वे स्वभावस्य विहिते भूषणान्तरे भेदावबो भेदावबोधः प्रकटस्तयोरप्रकटोऽथवा स्पष्टे सर्वत्र संसृष्टे रस्पष्टे शङ्करस्तथा अलङ्कारान्तराणां च विषयो नावशिष्यते स्पष्टे सर्वत्र संसृष्टिरस्पष्टे संस्कर शङ्करस्ततः अलङ्कारान्तराणां च विषयो नावशिष्यते स्पष्टे सर्वत्र संसृष्टिरस्पष्टे शङ्करस्ततः अलङ्कारान्तराणां च विषयो नावशिष्यते व्यापार प्राधान्यवादी कुंतकः कवि व्यापारस्य काव्य जीवितत्वम् अभ्युपैति कवि व्यापारस्य काव्य जीवितत्वम् अभ्युपैति कवि व्यापारो नाम वैदग्ध्य भंगी भणितिः तदेव वक्रोक्तिः इति कथ्यते अतो वक्रोक्तिर्न कश्चित् अलङ्कारः अपितु काव्यस्य स्वरूपाधायको वैदग्ध्य द्योतको व्यापारः इति श्रुतिभिः विभावनी श्रोतारः अग्रे सराम ओम पुण्य पाप रहिताय वासुदेवाय नमः अहरः गीता संदेशः पुण्य पापानि कर्माणि स्वयं कुर्वन्ति मानवा अज्ञानेनैव मुह्यन्तः गीताचार्यमहं भजे अज्ञानेन मोहिता सन्तः मानवाः पुण्य पाप कर्माणि स्वयमेव कुर्वन्ति स्वबन्धाय स्वयं कारण न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः भगवान यस्यापि पापं वा पुण्यं वा स्वयं न स्वीकरोति अज्ञानिनां ज्ञानम् अज्ञानेन पिहितं वर्तते तेन जीवाः मोहं प्राप्नुवन्ति भगवान स्वभक्तानां पापानि स्वीकरोति इति केभ्यः सन् भक्तेभ्यः पुण्यं प्रददाति इति नैके जानन्ति एवं ज्ञात्वा नैके नाना पाप कर्माणि ज्ञात्वा कुर्वन्तः तानि सर्वाणि भगवती समर्पयन्ति एतेन स्वपापानि परिहृतानि इति जानन्ति भावना एषा सर्वथा अनुचिता यतो हि मानवाः स्वविद्यया स्वैः कृतकर्म फलानि स्वयं अनुभवेयुः तत्र ईश्वरस्य दायित्वं न विद्यते परन्तु भगवान प्रत्येकमपि विवेकं दत्तवान् खलु एतस्य विवेकस्य उपयोगे अकृते चेत् अज्ञानिनः स्वकृतानां पुण्यपापकर्मणां स्वयमेव भोक्तारो भवेयुः अज्ञानेन एव कर्माणि अज्ञानेन एव कर्माणि अज्ञानेन एव ज्ञानं विहितानि भवन्ति तस्मान् मनुष्याः दुःखसागरं निमग्ना भवन्ति श्रोतारः अग्रे सरामः त्रिषु राज्येषु भारतीय जनता पक्षस्य विजयः किं संदिशति डॉक्टर वी डी हेगड़े में शुरू पंचराज्यानां विधानसभा निर्वाचनानि संपन्नानि फलितांशश्च प्रकटितः राजस्थान मध्य प्रदेश छत्तीसगढ़ेषु भारतीय जनता पक्षस्य विजयो बहु व्याहरत् मोदीवर्यस्य राष्ट्रियान्ताराष्ट्रिया च वर्चस्विता न्यूना न जाता INDIA पक्ष समूहस्य विजिगीषा भग्ना जाता आत्मानं मोदीवर्यस्य प्रतिद्वन्द्विनं मन्यमानो राहुलः परास्तः मतदातृभ्यः प्रतिज्ञातानि उपायनानि न जापयन् इति विचिन्त्य सोऽभवत् किं कर्तव्यता मूढः लोकसभा निर्वाचनेषु महाविजयं प्रतीक्षमाणानां राजकीयं गणितम् अस्खलन् जातिगता जनगणना जापयति इति विचिन्तितवतो राहुलस्य आलोचनाक्रमः फलदो न जाता राहुल मंतरेण को भवेत्
मोदी प्रतिस्पर्धी राष्ट्रस्तरे इति अपि प्रश्नः उत्तरम् अपेक्षते। भारतं भारतरूपेण संरक्षितुं मोदीवर्य एव अवलम्बनः इति समदिशत्। निर्वाचन जय। भारतस्य अर्थव्यवस्था कृष्णे जगति तृतीयस्थानं द्रागेव लप्स्यते इति प्रतिज्ञातवान् मोदीवर्यः। विश्वसनीयो जातः हिन्दीभाषिणः प्रदेशः मोदीवर्येण सह भारतीय जनता पक्षेण सह च स्थिताः स्थास्यन्ति चेति यत् सन्देष्टव्यम् आसीत् तत् इदानीं सन्दिष्टम्। विज्ञानस्य आविष्करणं भारतेन। पश्चिम बंगाल प्राचीन कालादेव भारतवर्षं विज्ञानचर्चायाः पृष्ठभूमिः आसीत्, परन्तु आधुनिकाः भारतीयजनाः विज्ञानस्य उद्भवः अस्माकं राष्ट्रे नाभवत् परन्तु विदेशे अभवत् इति चिन्तयन्ति। अतः महाभागैः सर्वाग्रे एव शास्त्रप्रमाणैः युक्तिभिश्च विषयोऽयं स्पष्टीकृतः यत् अस्माकं स्वदेशे एव विज्ञानस्य उद्भवो भवत्। यथा मह्याकर्षणशक्तिः न्यूटनेन आविष्कृता इति सर्वे स्वीकुर्वन्ति, किन्तु राववर्येण प्राचीन गणितविद्यायाः आधारस्वरूपा लीलावती इति ग्रन्थस्य प्रासंगिक वचनम् उद्धृत्य प्रमाणीकृतं यत् न्यूटन वर्यस्य बहु प्रागेव भास्कराचार्यपादैः मह्याकर्षण शक्ति आविष्कृता। पूरा ऋषयः यदा वैज्ञानिक चिन्तनं प्रतिपादयितुम् ऐच्छन् तदा संस्कृत भाषाम् एव माध्यम रूपेण च अचिन्वत्। अतः विज्ञानस्य धारणा न तु नूतना अपि तु प्राचीना। पूरा अस्माकं ऋषयः संस्कृत भाषया एतावत् शोधकार्यं कृतवन्तः यत् अखिले भूमण्डले संस्कृत भाषा अपि व्याप्ता जाता इति दिल्ली JNU विश्वविद्यालयस्य संस्कृत प्राच्य विद्याध्ययन संस्थानस्य वरिष्ठाध्यापकः चौधरी उपेन्द्र राव महाभागः उपन्यासम् अकरोत्। पश्चिम बंगालस्य विश्वभारती विश्वविद्यालयस्य अध्यापकवृन्द छात्राः च कार्यक्रमे आसन्। श्रोतारः अग्रे सरामः। जलबन्धः आरक्षकवशे। नवदेहली तेलंगाना प्रान्तस्य अधीने विद्यमानं नागार्जुन जलबन्धं वशीकृतवन्तो आन्ध्रप्रदेशस्य 400 आरक्षकाः माकिं 10,000 क्यूसेक्स जलस्य विमोचनं कृतवन्तः। घटना ऐसा गुरुवासरे मध्यरात्रो अघटी। तेलंगाना राज्ये निर्वाचने प्रवृत्ते दिने मध्यरात्रो 1 आन्ध्रस्य प्रदेशस्य 400 आरक्षकाः नागार्जुन सागर जलबन्धं प्राप्य तत् सम्पूर्णतया स्ववशम् अकुर्वन् ततः जलं व्यमोचयन्। समयेऽस्मिन् राज्ययोः आरक्षकाणां मध्ये वाग्वादः प्राचलत्, तथापि आन्ध्रस्य आरक्षकाः जलविमोचने यशस्विनो सञ्जाताः। नागार्जुन सागर जलबन्धाय निर्मिते दक्षिणकुल्याद्वारा जलं विमोचितम्। एतस्याः घटनायाः अनन्तरं जागरणं प्राप्तवान् तेलंगाना सर्वकारः जलबन्धप्रदेशे आरक्षक भद्रताम् अधिकम् अकरोत्। जलबन्धस्य वशीकरणं जलस्य विमोचनम् इति प्रकरणद्वये नागा नलगोंड आरक्षकालये तेलंगाना राज्यारक्षकाणाम् उपरि प्रकरणं पञ्जीकृतम्। पंचदशोत्तर 2000तमे वर्षे फेब्रुवरी 23 दिनांके आन्ध्रारक्षकाः जलप्रेषणाय प्रायतन्त, परं तेलंगाना आरक्षकाः प्रथमम् एव ज्ञात्वा तान्यरुन्धन्। नागार्जुन सागर जलबन्धः तेलंगाना सर्वकारस्य जलयोजना सचिवालयस्य नियन्त्रणे वर्तते। श्रोतारः अग्रे सरामः। दीर्घवेणीयुता भारत सुंदरी उत्तर प्रदेशः केशरक्षणे अर्थात केशरक्षणे महिलाः यावत् कष्टम् अनुभवन्ति इति जानीमः एव, परमत्र काचन महिला गतेभ्यः 30 वर्षेभ्यः स्वकेशान् ध्यानपूर्वकं संरक्ष्य अष्टपादपरिमितम् अवर्धयत्।
उत्तर प्रदेशस्य स्मितायाः परिश्रमाय दीर्घकेशयुता इति गिन्नेस् प्रमाणपत्रम् अपि प्राप्नोत्। एषा त्वकेशुरक्षायै प्रतिदिनं 45 निमेषाणाम् उपयोगं करोति। अग्रे सरामः श्रोतारः। इंडोनेशियायां ज्वालामुखी स्फोटः। इंडोनेशिया माउंट मरापी इत्यत्र ज्वालामुखेः स्फोटेन 11 पर्वतारोहिणः मरणम् आप्नुवन्। लुप्ताः 12 पर्वतारोहिणां शोधकार्ये निरताः सन्ति। 75 पर्वतारोहिणो 2900 मीटर औन्नत्यं पर्वताम् आरोढुं प्रारब्धवन्तः। सहसा ज्वालामुख्याः स्फोटनेन तिमिरधूमेन आवृताः ते। तेन 8 जनानां दग्धक्षतम् अभूत्। दग्धक्षतान् जनान् चिकित्सालये शुश्रूषमाणाः सन्ति इति स्थानीय शोधरक्षणकार्याचरणस्य अधिकारी ह्यारी अगस्टियन् अवदत्। पश्चिम सुमात्रायाः आगम प्रान्ते स्थिते माउंट मरापे इत्यत्र माउंट मरापे इति अत्र सहसा स्फोटनेन आकाशे 3000 मीटर ऊर्ध्वतां यावत् भस्म स्फोटित कारणेन गाढं स्तरम् अनिर्मात्। 49 जनान् यशस्वीतया अरक्षन्। सर्वान् पर्वतारोहिणो रक्षितुं भद्रतादलीयाः नियोजिताः सन्ति। धूमेन रक्षणाय जनेभ्यः उपनेत्रम् मुख कवचानां च वितरणं कृतम् इति अधिकारी अवदत्। श्रोतारः, अद्यतनीय वार्ता अत्र समाप्यते। मिलामः पुनः अभिनववार्ताभिः श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतं। वन्दे संस्कृतमातरं, वन्दे भारतम्।